पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् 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 पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं
तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् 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 तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम्
तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नीमनोरमाम् देवी मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसारसागरस्याकुलोद्भवाम्
पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम् पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्याकुलोद्भवाम्